अथ सप्तदशोऽध्यायः। अर्जुन उवाच। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। अथ सप्तदशः अध्यायः। श्रद्धात्रय विभाग योगः। अर्जुनः उवाच। ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धया अन्विताः तेषां निष्ठा तु का कृष्ण सत्त्वम् आहो रजः तमः। अथ सप्तदशोऽध्यायः। अथ सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगः। श्रद्धात्रयविभागयोगः। अर्जुन उवाच। अर्जुन उवाच। ये शास्त्रविधिमुत्सृज्य। ये शास्त्रविधिमुत्सृज्य। यजन्ते श्रद्धयान्विताः। यजन्ते श्रद्धयान्विताः। तेषां निष्ठा तु का कृष्ण। तेषां निष्ठा तु का कृष्ण। सत्त्वमाहो रजस्तमः। सत्त्वमाहो रजस्तमः। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः। तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः। तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः। तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः।